परिगृहीतमृतेन सर्वं माजेन यसायते तत्त्वहोता तन्मे मनः शिव संकल्पस्तो जिस्मिन् च सामेषु प्रतिचारथना भाविवाराः जिस्मिन् चित्तगुं सर्वभूतं प्रजानां तन्मे मनः शिव संकल्पस्तो सुखारतिरजवानिव जन्मनुख्याने नीयते भेषु विर्वाजिन इव प्रतिशञ्जत जिरञ्ज विषं तन्मे मनः शिव संकल्पस्तो हरिः ओं मा सहस्रशीरिका पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वतः प्रतिपादते च दशाङ्गुलम् पुरुष एवेदगुं सर्वं जजभूतं जजभाभ्यम् उदामितद्वशेषान्नो जतन्नेनातिरोहति एतावान् महिमा तो जायास पुरुषा पादोष विश्वाभूत